ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया करुणया विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः भाद्रपदमासे कृष्णपक्षे इन्दिरा एकादश्यां भौमवासरे एतदनुसारम् अक्टोबर् मासस्य 10 दिनाङ्के 23 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्र अवसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा भवतः सर्वान् अभिवाद्य च मङ्गलाचरणपूर्वकं स्वजीवनं मङ्गलं कर्तुं पुनः एकवारं वयं यतामहे। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। तर्हि इदं ब्रह्मतत्त्वं जगतः भिन्नं नास्ति, जगत् अपि ब्रह्मतत्त्वात् भिन्नं नास्ति। इदं ब्रह्म जगति अस्ति, जगत् ब्रह्मणि अस्ति। जगत् पृथक् अस्ति इति अस्माभिः न कल्पनीयं न विचारणीयम्। तथापि यदि एतादृशं विचार्यते चेत् मृषा अस्ति, वृथा अस्ति, निरर्थकम् अस्ति, असत्यम् अस्ति, भ्रमः अस्ति, भ्रान्तिः अस्ति इति अस्माभिः ज्ञातम्। ततः अग्रे अस्ति भ्रान्तस्य यद्यद् भ्रमतः प्रतीतं ब्रह्मैव तत्तद्रजतं हि शुक्तिः इदन्तया ब्रह्म सदैव रूप्यते त्वारोपितं ब्रह्मणि नाम मात्रम्। भ्रान्तस्य यद्यद् भ्रमतः प्रतीतं ब्रह्म एव तत् तत् रजतं हि शुक्तिः इदन्तया ब्रह्म सत् एव रूप्यते तु आरोपितं ब्रह्मणि नाम मात्रम्। एवं प्रकारेण अग्रिमः अयं श्लोकः अस्ति। यः मनुष्यः भ्रान्तः अस्ति, भ्रमितः अस्ति,
सः किं करोति भ्रमति, तस्य भ्रमणा चलति, किन्तु भ्रमः यदि दूरं न भवति चेत् भ्रमणायाः किं फलम्? वस्तुतः यः भ्रान्तः अस्ति स एव भ्रमितः अस्ति। तथापि अत्र इदमेकम् उत्तमं यदुक्तम् अस्ति तदस्ति, भ्रान्त्याम् अस्ति किन्तु किं पश्यति, केवलं ब्रह्मतत्त्वं पश्यति। शास्त्रेषु जडस्य चर्चा कृता वर्तते, जडः कीदृशः भवति। विशेषतः श्रीमद्भागवत महापुराणे दशमस्कन्धे पञ्चमस्कन्धे जडभरतचरिते इदं वर्तते। तर्हि जगत् वा जगति विद्यमानाः सर्वेपि जनाः विचारयन्ति यदयं जडः, किन्तु वास्तविकरूपेण तस्य पार्श्वे एव कुञ्चिका भवति। सर्वविधतालकानाम् उद्घाटनाय या एका अपेक्षिता कुञ्चिका वर्तते, सा कुञ्चिका यस्य हस्ते अस्ति तस्यैव सम्बोधनं भवति जड इति नाम्ना, जड इति सम्बोधनेन। तद्वत् यः भ्रान्तः अस्ति, भ्रमितः अस्ति, सः जगति परिभ्रमति चेत् यः बुद्धिमान् मनुष्यः यथा जगत् पश्यति तस्मादपि अधिकम् उत्तमं जगत् अयं भ्रान्तः भ्रमितः कश्चित् जडः जगत् पश्यति। अस्माभिः कदापि अनुभवः न कृतः, किन्तु ये मार्गे स्थिताः सन्ति, रात्रौ तत्रैव निवसन्ति, तेषाम् ईश्वरे यः विश्वासः अस्ति तादृशः विश्वासः भवने ये निवसन्ति ते न कुर्वन्ति। अस्माभिः श्रुतमस्ति, अयं मम अनुभवः अस्ति। सामान्यजनः यथा भगवती विश्वसिति तथा सुखसुविधा सम्पन्नः जनः अपि भगवती कदाचित् न विश्वसिति। अयम् एकः महान् भेदः। जगति यावन्तः जनाः सन्ति ते सर्वेपि जगत् पश्यन्ति, किन्तु सर्वेषामपि जगदवलोकने दृष्टिः भिन्ना भिन्ना अस्ति। दृष्टिः भिन्ना भिन्ना अस्ति। कः कया रीत्या जगत् पश्यति इति अस्माभिः द्रष्टव्यं भवति। श्रीमद्भागवत महापुराणे दशमस्कन्धे यदा भगवान् श्रीकृष्णः मथुरां प्रविश्य कंससंहाराय उद्युक्तः भवति, तस्मिन् समये तत्र एकं मल्लयुद्धं भवति। कुवलया पीडेन सह यदा इदं तुमुलं भवति तस्मिन् समये भगवान् कृष्णः तत्र समराङ्गणे अस्ति, युद्धशालायां मल्लशालायाम् अस्ति। तस्मिन् समये तत्र बहवः द्रष्टारः सन्ति, किन्तु सर्वेषामपि दृष्टिः भिन्ना भिन्ना वर्तते। तद्वत् जगति बहवः जनाः सन्ति, किन्तु के कया दृष्ट्या जगत् पश्यन्ति इति ते एव जानन्ति। अहं जगत् पश्यामि, किन्तु अहं जगति किं पश्यामि? भवन्तः जगत् पश्यन्ति, किन्तु जगति किं पश्यन्ति तदपि द्रष्टव्यमस्ति। तत्र यथा मल्लानाम् असनिनॄणां नरवरस्त्रीणां स्मरो मूर्तिमान्, गोपानां श्वजनो सतां क्षितिभुजां, शास्ताश्वपित्रो शिशुः, मृत्युर्भोजपते विराड विदुषां, तत्त्वं परं योगिनां, वृष्णीनां परदेवतेति विदितो रङ्गं गतः साग्रजः। एतादृशः तत्र श्लोकः अस्ति। तर्हि तत्र कंसः यदा भगवन्तं श्रीकृष्णं पश्यति तदानीम् अयं मम भागिनेयः अस्ति तया दृष्ट्या न पश्यति, अयं मम कालः अस्ति तथा पश्यति। किन्तु तत्र ये अन्ये गोपबालकाः आसन् ते गोपबालकाः पश्यन्ति अयं कृष्णः अस्माकं स्वजनः अस्ति, आप्तजनः अस्ति, प्रियजनः अस्ति। केचन गोपाः भवतु तत्र समराङ्गणे युद्धभूमे बहिः स्थित्वा युद्धं पश्यन्ति,
किन्तु तथापि तत्र स्थित्वा ते वदन्ति अहं तवास्मि, अहं तवास्मि। तर्हि जगति किं किम् अस्ति इति न, किन्तु कः जनः कया दृष्ट्या जगत् पश्यति तद् महत्त्वपूर्णम् अस्ति। अत्र भ्रान्तस्य एकस्य जीवस्य उदाहरणं दत्तं वर्तते। कश्चित् एकः भ्रान्तः अस्ति, भ्रमितः अस्ति, किन्तु भ्रमतः यद्यत् पश्यति, यद्यत् प्रतीतं भवति तत्सर्वं ब्रह्म एव तत्तदस्ति इति। यथा समुद्रतटं गच्छति कश्चित्, तत्र भ्रमति चेत् तत्र रजतम् अवलोक्यते सुप्तौ, सुप्तौ रजताभासः। तर्हि तत्र केचन पदार्थाः तादृशाः भवन्ति यत्र अस्माकम् अनुभूतिः भवति यद् इदं रजत्, अन्यत् किमपि नास्ति। एवं प्रकारेण यः मनुष्यः समग्रेऽस्मिन् विश्वस्मिन् ब्रह्मतत्त्वम् एव पश्यति, कारणं तदेकं तत्त्वमेव सदा सर्वदा उपस्थितमस्ति, अन्यत् सर्वं कदाचित् उपस्थितं भवति, कदाचित् न भवति। सूर्यः दिवसे उपस्थितः भवति, दिवसे अपि कदाचित् कस्मिंश्चित् ऋतौ न उपस्थितः भवति, तद्वत् चन्द्रमाः अपि उपस्थितः भवति, कदाचित् न भवति। अमावास्यां भवति चेत् अमावास्यायां तस्य उपस्थितिः न भवति। वृष्टिकालः भवति चेत् जलस्य आविर्भावः भवति, वृष्टिः भवति, पश्चात् न भवति। किन्तु एकं ब्रह्मतत्त्वं तादृशमस्ति यत् तत्त्वं सदा सर्वदा उपस्थितम् अस्ति। दिवसः भवति वा रात्रिः भवति, वसन्त ऋतुः भवति वा ग्रीष्म ऋतुः भवति, यः कोऽपि कालः भवति, सर्वस्मिन् सर्वदा अयम् एकः भावः, इदमेकं तत्त्वं सदा सर्वदा उपस्थितमस्ति, नाममात्रमिति। स्वारोपितं ब्रह्मणि नाममात्रम्। अस्माभिः यस्य यस्य वस्तुनः, यस्य यस्य पदार्थस्य नामोल्लेखः क्रियते, वास्तविकरूपेण तस्य वस्तुनः उल्लेखः नास्ति, अपि तु ब्रह्मणः एव विभिन्न नाम्ना उल्लेखः अस्ति। पदार्थः भिन्नः, नाम्ना तस्य पदार्थस्य घोषणा भिन्ना, किन्तु तद् ब्रह्मणः एव एकं स्वरूपम् अस्ति इति अस्माभिः चिन्तनीयं भवति। भवतु अहम् एतस्य पदार्थस्य अनेन नाम्ना उल्लेखं करोमि, किन्तु वस्तुतः इदं ब्रह्म इति विचिन्त्य अस्माभिः निर्णयः कर्तव्यः भवति। इति विचिन्त्य अस्माभिः निर्णयः कर्तव्यः भवति। यस्य मनुष्यस्य मतिः सम्यक् प्रकारेण कार्यं न करोति, सः मूढः अस्ति, भ्रमितः अस्ति इति वक्तुं शक्यते। किन्तु सः मनुष्यः, सः मत्तः जनः कया रीत्या जगति परिभ्रमणं करोति, कया रीत्या जगत् पश्यति, एतदपि अस्माभिः द्रष्टव्यं भवति। जगतः अनुभवः तेन कया रीत्या क्रियते। द्वौ मनुष्यौ समुद्रतटे स्थितौ स्तः। एकः मनुष्यः विचारयति, एतस्मिन् समुद्रे बहूनि रत्नानि सन्ति, भवतु अहं तानि सर्वाण्यपि रत्नानि नेच्छामि, किन्तु एकवारं द्रष्टुम् इच्छामि। अपरः एकः जनः विचारयति, एतस्मिन् समुद्रे बहवः मत्स्याः सन्ति, यदि एकवारं तान् मत्स्यान् अहं प्राप्स्यामि चेत् मम जीवननिर्वाहः सम्यक् प्रकारेण भविष्यति। यः मनुष्यः विचारयति, अत्र रत्नानि सन्ति इति कृत्वा समुद्रस्य एकं नाम अस्ति रत्नाकरः, तद्वदेव अपरः जनः विचारयति, एतस्य समुद्रस्य एकं नाम अस्ति मत्स्यालयः। एकमेव स्थानं वर्तते, किन्तु तस्य स्थानस्य कः जनः कया रीत्या अवलोकनं करोति तद् महत्त्वपूर्णं वर्तते।
कश्चिदेकः जनः तादृशः तत्र आगतः। श्रीमद्भगवद्गीतायाः 10ध्याये परमात्मना विभूतियोगे यद् वर्णितमस्ति यत् सरसामस्मि सागरः। ओ इयं तु विभूतिः अस्ति परमात्मनः। समुद्रः, सागरः, रत्नाकरः, जलनिधि, पयोधि, उदधि, वारान्निधि। अयं सागरः परमात्मनः एका विभूतिः अस्ति। तर्हि तेन दृष्ट्या समुद्रं पश्यति। एकमेव जगत्, किन्तु तस्य जगतः अवलोकनं सर्वेपि भिन्न भिन्न दृष्ट्या कुर्वन्ति। कथनस्य इदं तात्पर्यं। तद्वत् एकमेव ब्रह्म तत्त्वं, किन्तु केचन जनाः पदार्थरूपेण संज्ञां कृत्वा उल्लेखं कुर्वन्ति, केचन जनाः वस्तूनाम् उल्लेखपूर्वकं ब्रह्मणः निर्देशं कुर्वन्ति। किन्तु वस्तुतः भवतु पदार्थदृष्ट्या वस्तुदृष्ट्या भिन्नैः भिन्नैः नामभिः अस्माभिः एतस्य उल्लेखः क्रियते, किन्तु अन्ततो गत्वा इदं ब्रह्मतत्त्वमस्ति इति अस्माभिः न कदापि विस्मर्तव्यं भवति। अत्र कथनस्य इदं बीजं वर्तते। भगवत्पादाः तद् निवेदयन्ति, कथयन्ति यद् मूर्खजनः यथा जगत् पश्यति तस्य दृष्टिः काचित् विलक्षणा भिन्ना भवति। कारणं सः मूर्खः न जानाति अहं मूर्खः अस्मि, एवं च सर्वेपि जनाः मां मूर्खसंज्ञया अवगच्छन्ति। स तु स्वस्मिन् भवति अहं यादृशः अस्मि तादृशः अस्मि। मार्गे एवमेव भ्रमति केशान् विकीर्य। वस्त्राणामपि ज्ञानं नास्ति, कीदृशानि वस्त्राणि मया धृतानि सन्ति, जनाः पश्यन्ति किं विचारयन्ति इति तस्य मनसि नास्ति। स्वस्मिन् भवति, एवं च स्वदृष्ट्या एव जगत् पश्यति। एतादृशः कश्चित् भ्रमितः जनः यत्र यत्र गच्छति यद्यत् पश्यति तत्र तत्र ब्रह्मणः कश्चित् एकः विलक्षणः भावः तस्य हृदि समुत्पन्नः भवति। तर्हि अत्र इदमेव अस्माभिः ज्ञेयमस्ति यद् वास्तविकरूपेण यदि किमपि जगति प्रष्टव्यमस्ति द्रष्टव्यमस्ति चेत् ब्रह्मतत्त्वमस्ति। ब्रह्मतत्त्वं विहाय अन्यत् किमपि नास्ति। अनुभवः कर्तव्यः, अनुभूतिश्च कर्तव्या चेत् अयम् एकः एव अनुभवः कर्तव्यः अस्ति। चैतन्यातिरिक्तं ब्रह्मातिरिक्तं एतस्मिन् जगति अन्यत् किमपि नास्ति इति अस्माभिः अवगन्तव्यमस्ति। सर्वभूतेषु यः पश्येत्, सर्वेषु जीवेषु। श्रीमद्भागवत महापुराणे 11 स्कन्धे नवयोगीश्वराणाम् एकः संवादः अस्ति। बहु उत्तमः अयं संवादः। संवादस्य इदमेव तात्पर्यमस्ति यदस्माकं दृष्टिः अभेददृष्टिः भवतु, भेदरहिता दृष्टिः भवतु, अद्वैतभावपूर्णा दृष्टिः भवतु इति तत्र कश्चिदेकः उपदेशः भगवता श्रीकृष्णेन उद्धवाय प्रदत्तः वर्तते। इदन्तया अस्माभिः यस्य निर्देशः क्रियते, एतस्य श्लोकस्य तृतीये चरणे एकः शब्दः अस्ति इदन्तया। अनेन नाम्ना एतस्य वस्तुनः अहम् उल्लेखं करोमि, अनेन नाम्ना उल्लेखं करोमि। इदन्तया, इदम् एतदस्ति, इदम् एतदस्ति, एवं प्रकारेण अस्माभिः या संज्ञा क्रियते। ब्रह्म सदैव रूप्यते। अत्र रूप्यते इति क्रियापदमस्ति। रूप्यते नाम अवगम्यते, बोध्यते, निर्देशः क्रियते, आरोपणं क्रियते। भवतु अस्माभिः वस्तुनः उल्लेखः क्रियते, किन्तु वास्तविकरूपेण तत्र ब्रह्मतत्त्वं विद्यमान् अस्ति इति अस्माभिः रूप्यते, आरोप्यते, अवगम्यते वा अवगन्तव्यं भवति। अत्र ब्रह्मतत्त्वमेवास्ति इति अस्माभिः अवगन्तव्यं। भवतु अहम् एतस्य वस्तुनः उल्लेखं करोमि, किन्तु एतस्मिन् वस्तुनि ब्रह्मतत्त्वमस्ति इति रूप्यते। अतः अत्र उक्तम् एतस्य चैतन्यस्य एव सर्वत्र व्याप्तिः अस्ति इति अत्र कथनस्य बीजं वर्तते। चैतन्यतत्त्वं विहाय अन्यत् किमपि नास्ति। इदन्तया अस्माभिः निर्देशः क्रियते। भवतु तत्र वस्तु भिन्नमस्ति, भावः भिन्नः अस्ति, नाम भिन्नमस्ति, पदार्थः भिन्नः अस्ति, किन्तु तत्र स्वरूपम् एकमेव वर्तते ब्रह्मणः। ब्रह्मणः एकम् एव स्वरूपं तत्र उपस्थितं वर्तते। गुर्जरभाषायां कश्चिदेकः कविः
भक्त प्रवरः नरसिंह मेहता प्रवरः भक्त प्रवरः अयम् यदा एतस्य तत्त्वस्य अनुभूतिं करोति तस्मिन् समये वदति तत्र लिखति ब्रह्म लट्काकरे तर्हि समुद्रे ये तरंगाः सन्ति तान् तरंगान् दृष्ट्वापि कश्चित् जनः विचारयति ओ ब्रह्म तत्त्वं कीदृशम् अद्भुतम् अस्ति कश्चित् जनः प्रवाहितां नदीं पश्यति चेदपि सः विचारयति ओ ब्रह्म तत्त्वं कया रीत्या प्रवाहितं भवति कश्चित् जनः पर्वतं पश्यति पर्वतं दृष्ट्वा सः वदति ओ उन्नतं ब्रह्म तत्त्वं वर्तते एवं प्रकारेण जगति यद्यदवलोक्यते तत्र तत्र ब्रह्म तत्त्वस्य अनुभूतिः भवति एवं च तस्य उल्लेखः भवति चेदेव दृष्टिः अस्ति चेदेव यद्दृश्यं दृष्टं तत् सार्थकतया दृष्टं नान्यथा एवमेव स्थितम् अतः ब्रह्मणः अतिरिक्तम् अन्यत् किमपि नास्ति एकं ब्रह्म तत्त्वम् एव विविधनाम्ना विविधेषु पदार्थेषु क्रीडां करोति इदं ब्रह्मतत्त्वं क्रीडति इदं न विस्मर्तव्यम् ब्रह्म क्रीडति यथा माता यशोदा विचारयति यद् इदानीं बालकृष्णः इतोपि नागतः गोचारणलीलायां गतः इतोपि नागतः क्रीडां कर्तुं गतः गोपबालकैः सह तथापि अयं नागतः सा यशोदा तथा न विचारयति यद् अयं क्रीडति इति न अनेन कारणेन सर्वेपि सर्वमपि क्रीडति इति तया विचारणीयं भवति किन्तु सा तथा न विचारयति अतः अत्र उक्तं वर्तते यद् इदं ब्रह्मतत्त्वं क्रीडति जगति क्रीडति यस्य यस्य वस्तुनः यस्य यस्य पदार्थस्य अस्माभिः सूक्ष्मेक्षिकया अवलोकनं क्रियते तत्र तत्र वास्तविकरूपेण ब्रह्मतत्त्वं क्रीडति अतः अस्माभिः एतस्य श्लोकस्य तया दृष्ट्या उल्लेखः कर्तव्यः भवति यत् सम्पूर्णम् इदं जगत् ब्रह्मरूपेण क्रीडति 84 लक्ष परिमिताः योनयः सन्ति तस्यां योन्यां कया रीत्या ब्रह्मतत्त्वं क्रीडति पश्यन्तु एकवारं भवन्तः चेत् ज्ञानं भविष्यति अतः अत्र उक्तम् इन्द्रियगोचर रूपेण इयं क्रीडा वर्तते किन्तु सर्वेपि नावगच्छन्ति सर्वेपि न जानन्ति यस्य श्रद्धा अस्ति यस्य विश्वासः अस्ति यः विचारयति स एव पश्यति स एव अनुभवं करोति अतः एकस्मिन्नेव जगति विविधाः विचारपूर्णाः जनाः सन्ति नान्यथा जगत् तु एकमेव किन्तु भगवत्पादाः कथयन्ति तद् इदम् एकं जगत् अपि इदम् एकं ब्रह्मतत्त्वम् एव अस्ति तस्य अहं निर्देशम् इच्छामि तथापि वैविध्यपूर्णा दृष्टिः तत्र भवति इति कृत्वा जनाः विचारयन्ति अतः शास्त्राणि किं कुर्वन्ति दृष्टिदानं कुर्वन्ति दृष्टिदानम् यथा भगवान् श्रीकृष्णः दिव्यं ददामि ते चक्षु इत्यत्र दृष्टिकोणं यच्छति अर्जुनाय तद्वदत्र भगवत्पादाः अपि कथयन्ति अस्माकं स्थितिः अस्माकम् आविर्भावः अस्माकं जन्म अस्माकम् उपस्थितिः जगति अस्ति किन्तु जगति अस्माभिः कया दृष्ट्या किं द्रष्टव्यम् अस्ति तदर्थम् अहम् अत्र उल्लेखं निर्देशं वा करोमि यत् इदं जगत् कया दृष्ट्या द्रष्टव्यम् सर्वेपि पश्यन्ति किन्तु व्यापारिणः व्यापारदृष्ट्या एव पश्यन्ति ऋषयः मुनयः वने स्थित्वा नद्यास्तटे उपविश्य पर्वतकन्दरायां स्थित्वा जगद्दर्शनं कुर्वन्ति किन्तु तेषां दर्शनं भिन्नम् अस्माकं दर्शनं भिन्नम् कश्चित् जनः काश्मीरं गच्छति यत्र पुष्पस्य उद्यानानि सन्ति तर्हि कश्चित् व्यापारी तत्र गच्छति चेत् विचारयति अहम् अत्र आगत्य यदि एकवारं पुष्पाणां विक्रयं कर्तुम् उद्योगं कर्तुम् अत्र स्थास्यामि चेत् धनवान् भविष्यामि तद्वत् कश्चित् अपरः भक्तः तत्र गच्छति चेत् विचारयति अत्र तु पुष्पाणाम् उद्यानानि सन्ति प्रतिदिनम् अहं नूतनानि पुष्पाणि गृहीत्वा भगवतः अर्चनं कर्तुं शक्नोमि
तर्हि एकः विचारयति पुष्पं दृष्ट्वा भगवदर्चन विषये विचारयति, अपरः विचारयति पुष्पाणां विक्रयं कर्तुम्, उद्योगं कर्तुं, व्यवसायं कर्तुं, व्यापारं कर्तुं विचारयति। स्थानमेकमेव अस्ति, किन्तु द्वयोः अपि दृष्टिः भिन्ना अस्ति। तद्वत् जगत् एकम् अस्ति, किन्तु तस्मिन् एकस्मिन् जगति अपि ब्रह्मतत्त्वम् एकमेव अस्ति इति अस्माकं विचारः आवश्यकः इत्यस्य श्लोकस्य तात्पर्यं वर्तते। किन्तु अहम् अत्र अहं नाम भगवत्पादः कथयति, अहम् एतद् वक्तुम् इच्छामि यद् इदम् एकं ब्रह्म, यत्र ब्रह्म क्रीडति, इदं जगत् नाम किम्? अपरः कश्चित् जनः पृच्छति। शास्त्रेषु अपि एतस्य उल्लेखः वर्तते यद् इदानीम् अहं वच्मि। किं जगत् अर्थात् किम्? तर्हि इतः परम् अस्माभिः एतस्य श्लोकस्य यदि पूर्णतया अनुसन्धानं विहितम् अस्ति चेत् अस्माभिः किं विचारणीयम्? इदं जगत् अर्थात् ब्रह्मणः क्रीडास्थली। या क्रीडास्थली अस्ति, यस्य क्रीडास्थली अस्ति तदेव तत्र क्रीडति, तदेव नाम ब्रह्म। ब्रह्म एव तत्र क्रीडति, कारणं ब्रह्मणः इयं क्रीडास्थली वर्तते। वयं सर्वेपि क्रीडनकानि, ब्रह्मणः क्रीडनकानि। अतः ब्रह्म एकं तत्त्वम् अत्रागत्य क्रीडति, न केवलं तत्र वृन्दावने स्थित्वा रासलीलां करोति। तस्य रासलीला तु सर्वत्र भवति, सर्वदा भवति। किन्तु एकं स्थानम् अस्माभिः उद्घोषितं, कारणं वेदव्यासेन तथा प्रोक्तं यद् भगवता अत्र रासलीला विहिता शरदपूर्णिमायां। पश्चात् अस्माभिः तथा विचार्यते यद् वृन्दावनम् अर्थात् भगवतः रासक्रीडास्थली। किन्तु परमात्मनः रासः सर्वत्र चलति, तस्य क्रीडा सर्वत्र चलति। एकमपि स्थानं तादृशं रिक्तं नास्ति यस्मिन् स्थाने ब्रह्मणः क्रीडा न स्यात्, न चलति, न क्रीडति। सः सर्वत्र क्रीडति, सर्वदा क्रीडति। तथापि एकं स्थानं तु आवश्यकं। यथा वायुः सर्वत्र अस्ति, किन्तु तस्य अनुभूतिः कर्तव्या अस्ति चेत् व्यजनम् आवश्यकं, शीतयन्त्रम् आवश्यकं चेत् प्रतीतिः भवति। तद्वत् भगवता सर्वत्र रासक्रीडा क्रियते, किन्तु अनुभूतिः कर्तव्या अस्ति चेत् वृन्दावनं गन्तव्यमस्ति, चेत् गोकुलं गन्तव्यमस्ति, यत्र गोपिभिः सह भगवता रासक्रीडा रचिता। तद्वत् ब्रह्मतत्त्वं सर्वत्र अस्ति, किन्तु अहं कुत्र द्रष्टुम् इच्छामि, मम भावः कुत्र अस्ति इति अस्माभिः निर्देशः कश्चित् एकः कर्तव्यः अस्ति चेत् कर्तुम् अवसरः अस्ति। तद्वत् वायोः उदाहरणं वर्तते। तद्वत् अग्निः, सर्वेषु काष्ठेषु अग्निः अस्ति, सर्वेषु काष्ठेषु अग्निः अस्ति। किन्तु अस्माभिः यदा यज्ञः क्रियते वा महानसे भोजनं पच्यते, तस्मिन् समये तत्र अग्निः प्रज्वलितः भवति। कश्चित् श्मशानं गच्छति, तत्र अग्निः प्रज्वलितः भवति। किन्तु अग्निः सर्वत्र अस्ति, किन्तु प्रतीतिः तत्र भवति यत्र अग्निः प्रज्वलितः भवति। तद्वत् यत्र ज्ञानं प्रज्वलितम् अस्ति तस्य तत्र प्रतीतिः अस्ति यत् इदं जगत् परमात्मनः परब्रह्मणः क्रीडास्थली अस्ति। यावत् कालपर्यन्तं ज्ञानस्य अग्निः प्रज्वलितः न भवति तावत् कालपर्यन्तम् इदं ज्ञातुं न शक्यते। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते इति भगवद्गीताया वचनद्वयं बहु महत्वपूर्णं वर्तते। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। तर्हि अत्र ज्ञानं नाम किं? तर्हि इदं जगत् परमात्मनः क्रीडास्थली अस्ति। एतादृशं ज्ञानम् एव अभेददृष्टिं जनयति। सर्वाण्यपि कर्माणि कुत्रचित् एकस्मिन् स्थाने सम्मिलितानि भवन्ति, परिपूर्णानि भवन्ति चेत् तत् परिपूर्णयुक्तं स्थानमस्ति ज्ञानं। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। सर्वाण्यपि कर्माणि तत्रैव पूर्णानि भवन्ति। कश्चित् जनकसदृशः कश्चित् विरलपुरुषः भवति, यः जनकः कर्माणि कृत्वा परब्रह्मणः परमात्मनः अनुभवम् अनुभूतिं वा करोति। नान्यथा अस्माकं तु एकः एव मार्गः। कर्माणि क्रियन्ते, किन्तु यावत् कालपर्यन्तं शुद्धं विशुद्धं ज्ञानं न
प्राप्यते तावत् कालपर्यन्तम् इयं दृष्टिः न गच्छति, एतस्याः दृष्टेः विकासः न भवति। तर्हि पारमार्थिकदृष्ट्या अस्माभिः इदं चिन्तनीयमस्ति। अतः अद्य एतदस्माभिः मनसि धर्तव्यं यद् इदं जगत् नाम ब्रह्मणः क्रीडास्थली। इदं जगत् ब्रह्मणः क्रीडास्थली, अन्यत् किमपि नास्ति। नाम्ना रूपेण सर्वं भिन्नं भिन्नं प्रतीयते। पुनरेकवारं तद्वचनं स्मरामि, नाम रूपात्मकं जगत्, नाम रूपात्मकं जगत्। नाम्ना जगति विविधाः भेदाः समुत्पन्नाः भवन्ति। रूपेण कारणं तस्य तस्य वस्तुनः तत्तद् रूपमपि अस्ति, किन्तु यद्यद् रूपम् अस्माभिः अवलोक्यते, एकस्मिन्नेव उद्याने बहूनि पुष्पाणि भवन्ति, किन्तु कस्यचित् पुष्पस्य वर्णः भिन्नः, कस्यचित् पुष्पस्य वर्णः भिन्नः, किन्तु अस्माभिः अन्ततो गत्वा किम् उच्यते, इदमपि पुष्पम् इदमपि पुष्पम्। तद्वत् इदमपि ब्रह्म इदमपि ब्रह्म। रक्तं पुष्पं भवति, पीतं पुष्पं भवति, श्वेतं पुष्पं भवति, विविधाः वर्णाः सन्ति पुष्पस्य। अन्ततो गत्वा किम् उच्यते, पुष्पं कुसुमम्। तद्वत् अनेन नाम्ना एतस्य पदार्थस्य उल्लेखः, अनेन नाम्ना एतस्य वस्तुनः उल्लेखः, परिचयः, किन्तु अन्ततो गत्वा किम्, तर्हि अन्ततो गत्वा इदं सर्वमपि ब्रह्मतत्त्वम्। एतद् अत्र सिद्धं कुर्वन्ति भगवत्पादाः। अतः नाम रूपात्मकं जगत्, नाम्ना रूपेण एव ब्रह्मणः उल्लेखः भवति, किन्तु अस्माभिः तत्र ब्रह्मशब्दस्य प्रयोगः न क्रियते। यथा अस्माभिः नाम भगवत्पादैः एव उदाहरणं दत्तमासीत् घटस्य, कुम्भस्य। तत्र मृत्तिका अस्ति कारणरूपा, अस्माभिः तस्याः उल्लेखः कर्तव्यः भवति, किन्तु वयं तथा न विचारयामः, वयं तथा न पश्यामः। यस्य पदार्थस्य येन नाम्ना अस्माभिः उल्लेखः क्रियते, तद् नाम यदि एकवारं तस्मात् स्वीक्रियते, पश्चात् यद् अवशिष्टं भवति, अवशिष्यते, तद् ब्रह्मतत्त्वमस्ति। यस्य वस्तुनः यद् रूपम् अस्ति, तद् रूपं यदि तस्मात् वस्तुनः निष्कास्यते चेत् पुनः तत्र यद् अवशिष्यते तद् ब्रह्मतत्त्वमस्ति। अतः नाम्नः वस्तुनः यथा यथा अस्माभिः उल्लेखः क्रियते तथा तथा तत्र ब्रह्मतत्त्वम् अभिव्यक्तं भवति, यद् अवशिष्यते। उपनिषदः मन्त्रः अस्ति, पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णम् एव अवशिष्यते। यदि पूर्णं भवति चेदपि पूर्णतत्त्वमेव अवशिष्यते। उत्तमः अयं दार्शनिकः एकः सिद्धान्तः दर्शितः। यावत् कालपर्यन्तं जगति अस्माकम् उपस्थितिः अस्ति तावत् कालपर्यन्तं नाम्ना परिचयः अस्ति अस्माकं। सर्वेपि नाम्ना जानन्ति, किन्तु यदा अस्माकम् उपस्थितिः न भविष्यति, एतत् कलेवरं त्यक्त्वा यदा वयं गमिष्यामः तस्मिन् समये अस्माकं नाम अपि अत्र न भविष्यति। अतः नाम यदा निर्गच्छति, रूपं यदा निर्गच्छति, तस्मिन् समयेपि यस्य उपस्थितिः अस्ति तद् ब्रह्मतत्त्वम् अस्ति। एतस्य शरीरस्य एकं रूपम् अस्ति, एतस्य शरीरस्य एकं नाम अस्ति इति कृत्वा समये समये स्थाने स्थाने जनाः एतस्य उल्लेखं कुर्वन्ति, यद् अयं जनः अनेन नाम्ना प्रसिद्धः वर्तते, एतस्य रूपम् एतस्य स्वरूपम् एतादृशम् एतादृशम् अस्ति इति वर्णयन्ति। कियत् कालपर्यन्तं, यावत् शरीरम् अस्ति तावत् कालपर्यन्तं। पश्चात् शरीरं न भविष्यति चेत् पश्चादपि नाम भवति। केचन जनाः तथा विचारयन्ति, नास्ति, अस्माकं पूर्वजानां नामानि आसन् एव, किन्तु इदानीम् अस्माकं स्मरणे अस्ति। पिता पितामह प्रपितामह प्रप्रपितामह प्रप्रप्रपितामह तेषां नामानि इदानीम् अस्माकं स्मरणे नामानि तानि सन्ति न सन्ति। नाम न तिष्ठति, रूपं न तिष्ठति, किन्तु एतयोः द्वयोः परिसमाप्तिः भवति। पश्चादपि यत् तिष्ठति तद् ब्रह्मतत्त्वमस्ति। एतादृशस्य ब्रह्मतत्त्वस्य अत्र चर्चा विहिता वर्तते। अतः तद् एकम् एव अवशिष्यते, तद् ब्रह्मतत्त्वम्। यस्य कस्यापि वस्तुनः अस्माभिः विचारः क्रियते। एकः वृक्षः अस्ति, तस्मिन् वृक्षे
बहूनि पर्णानि सन्ति, बहूनि पुष्पाणि सन्ति, तत्र बहवः खगाः उपविश्य कलरवं कुर्वन्ति, किन्तु यदा तत् दृश्यम् अस्माभिः अवलोक्यते चेत् एकमेव दृश्यं तत्र द्रष्टव्यं भवति, यदत्र एकः एव वृक्षः, विविधाः शाखाः, विविधानि पर्णानि, विविधानि कुसुमानि, विविधाः खगाः, विविधः कलरवः, किन्तु एतत् सम्पूर्णमपि एकं दृश्यं ब्रह्मणः एव अस्ति इति दृष्ट्या यदि अस्माभिः अवलोक्यते चेदेव ज्ञातुं शक्यते यद् इदम् अस्तित्वं परमात्मनः एव अस्ति, इदम् अस्तित्वं ब्रह्मणः एव अस्ति। खगस्य अस्तित्वं नास्ति, वृक्षस्य अस्तित्वं नास्ति, कारणं तत् चिरन्तनं नास्ति। शाखायाः अस्तित्वं, पुष्पाणां, फलानां, पर्णानाम् अस्तित्वं कियत् कालपर्यन्तम्? यावत् कालपर्यन्तं ब्रह्मतत्त्वं विचारयति यद् एतस्य अस्तित्वं भवतु तावत् कालपर्यन्तम्। किन्तु यदा वृक्षस्यापि अस्तित्वं न भवति, पश्चादपि ब्रह्मणः अस्तित्वं भवति। किन्तु शाखा अस्ति, पुष्पम् अस्ति, पर्णम् अस्ति, फलम् अस्ति, खगाः सन्ति, नीडाः सन्ति, एकस्मिन् वृक्षे एव सर्वम् अस्ति। किन्तु यावत् कालपर्यन्तम् एकस्य वृक्षस्य अस्तित्वम् अस्ति तावत् कालपर्यन्तम् तस्य तस्य वस्तुना, तस्य तस्य पदार्थस्य अस्तित्वम् अस्ति। किन्तु एकस्य वृक्षस्य अस्तित्वं न भवति चेदपि यस्य अस्तित्वं भवति तत् तत्त्वम् अस्ति ब्रह्मतत्त्वम्। एतादृशस्य ब्रह्मतत्त्वस्य अत्र चर्चा कृता वर्तते। इदमेव ब्रह्मतत्त्वं शान्तमस्ति, इदमेव ब्रह्मतत्त्वं सत्यमस्ति, इदमेव ब्रह्मतत्त्वं शिवमस्ति, इदमेव ब्रह्मतत्त्वं सुन्दरमस्ति इति कृत्वा शान्तं, सत्यं, शिवं, सुन्दरम् इदं ब्रह्मतत्त्वम्। एतस्मिन् विषये अद्य अस्माभिः विचारः कर्तव्यः भवति। कालः जातः, पुनरेकवारम् एकादश्याः विशेषतः प्रणतिः, द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः परिसमाप्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।